व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अद्य स्वरितेनाधिकारः इति सूत्रस्य विवेचनं वर्तते। सिद्धान्तकौमुद्याम् एतस्य सूत्रस्य वृत्तिः भवति यत् स्वरितत्वयुक्तं शब्दस्वरूपम् अधिकृतं बोध्यम्। स्वरितत्वयुक्तं शब्दस्वरूपम्, यः शब्दः स्वरितत्वयुक्तः भवति तस्य अधिकारः बोधितव्यः। अधिकार इत्यस्य शब्दस्य कः अर्थः? अधिकारः व्यापृतिः। यथा लोके अधिकृतः ग्रामः ग्रामे असौ वर्तते, अतः सम्पूर्णं ग्रामं तत्र सः तेन सह ग्रामः व्यापृतः भवति एवं रूपेण गम्यते। एवं यस्य शब्दस्य उत्तरेषु सूत्रेषु अनुवृत्तिर्भवति तो तादृशी अनुवृत्तिरेव व्यापृतिः कथ्यते। स्वरितेन स्वरविशेषेण अधिकारः अर्थात उत्तरसूत्रेषु तस्य शब्दविशेष सूत्रविशेषस्य वा अनुवृत्तिः भवति। अनुवृत्तिर्नाम अनुवृत्तिरूप व्यापारः ज्ञातव्यः। यत् पदं शास्त्रकारेण स्वरिताख्यस्वर विशेष विशिष्टम् उच्चरितं भवति तत् उत्तरसूत्रेषु अनुवर्तते, तस्य अनुवर्तनं वा करणीयम् इति एतस्य तात्पर्यं जायते। एतस्य सूत्रस्य व्याख्यानं विदधाति कैयटः। स कथयति स्वरितेन अधिकारः इत्यत्र स्वरितेन यत्र या तृतीया वर्तते सा कस्मिन् अर्थे? एतस्मिन् विषये कैयटः कथयति स्वरितेन इति इत्थं भूतलक्षणे तृतीया, अर्थात् अत्र इत्थं भूतलक्षणे इति सूत्रेण अत्र तृतीया वर्तते, न तु हेतौ इति सूत्रेण तृतीया वर्तते। तेन किं भवति? स्वरितेन अधिकारः लक्ष्यते। यथा जटाभिस्तापसः, अत्र जटाभि तस्य तापसत्वं लक्ष्यते, तस्य जनस्य विशेषस्य। एवमेव स्वरितेन तस्य शब्दविशेषस्य अधिकारः लक्ष्यते। इत्थम् इत्थं भूतलक्षणेन इत्थं भूतलक्षणे इति सूत्रेण अत्र तृतीया व्यक्तिः वर्तते। अत्र कैयटः व्याख्याति स्वरितत्वं सूत्रस्थानां केवलम् अधिकार ज्ञानार्थं प्रतिज्ञायते। स्वरितत्व प्रतिज्ञानस्य फलं किं भवति? यतोहि यः अच् स्वरितः भवति तस्य स्वरितत्वेन उच्चारणं जायते, किन्तु तादृशम् अत्र स्वरितप्रतिज्ञानं नास्ति। अपि तु अत्र स्वरितेन अधिकारः लक्ष्यते, अर्थात् स्वरितत्वं सूत्रस्थानां केवलम् अधिकार ज्ञानार्थमेव प्रतिज्ञायते। न तु तत्र
तादृशः स्वरितत्वयुक्तः तस्य वर्णस्य शब्दस्य वा प्रयोगः विधातव्यः एवं रूपेण नास्ति। अधिकार शब्दः कीदृशः? यतो यदि पूर्वक्री धातोः तत्र घञ् प्रत्ययः अधिक्रियते इति अधिकारः, अधिक्रियते असौ अधिकारः एवं रूपेण भावे कर्मणि च घञ् प्रत्ययः, भावे चेत् क्रियते अधिक्रियते इति अधिकारः, अधिकरणम् अधिकारः एवं रूपेण तस्य विग्रहः भवति। अधिक्रियते यः सः अधिकारः एवं रूपेण तत्र कर्मणि घञ् प्रत्यये कृते सति एतस्य तादृशं व्याख्यानं जायते। अत्र अधिकारः इत्यस्य भवति अर्थः विनियोगः। यतो हि विनियोगः लोके अधिकारः उच्यते। लोके विनियोगः, विनियोगः अर्थात् विनियुज्यते इति विनियोगः, यस्य तत्र कार्यविशेषे विनियोजनं भवति। विनियोजनमेव तत्र अधिकारशब्देन उच्यते। यदा कश्चन ग्रामप्रमुखः भवति तत्र ग्रामस्य अध्यक्षत्वेन तस्य विनियोगः जायते इति कृत्वा सः तस्य ग्रामस्य यत् कार्यं विदधाति तत् कार्यं तत्र सर्वकारेण तस्य अध्यक्षेनैव सर्वाणि कार्याणि विधीयन्ते इति कृत्वा तस्य ग्रामे अधिकारः भवति इति कृत्वा ग्रामकार्यविषये तस्य विनियोगः भवति। एवमेव अत्रापि यस्य शब्दस्य सम्पूर्णसूत्रस्य अधिकारः भवति सः शब्दः तत्र सूत्रविशेषो वा यत्र यत्र अधिकारः तत्र तत्र स उपतिष्ठते, स्वम् अर्थं तत्र उपस्थापयति, तेन लक्षणं सिद्धिर्भवति। एवं रूपेण तेषां तत्र व्यापृतिः स एव विनियोगः इति वक्तुं शक्यते। एतस्य व्याख्यानं तत्र कैयटो नागेशभट्टः अपि कथयति। स्वरितत्वोच्चारणस्य अधिकारज्ञापनेन चारित्र्य अर्थात् प्रयोगो शास्त्रान्तरप्राप्तस्वरेण बाध्यते इत्यर्थः। स्वरितोच्चारणस्य अधिकारज्ञापनेन चारितार्थात् स्वरितत्व प्रतिज्ञानं यद्भवति तत् केवलम् अधिकारार्थमेव भवति इति कृत्वा शास्त्रान्तरप्राप्तस्वरेण तस्य बाधा भवति। अर्थात् शास्त्रान्तरेण प्राप्तः यः स्वरः सः बाध्यते। न च स्वरितत्वस्य अजधर्मत्वात् समासुर इत्यादि अग्रे अनुवर्तमान हलः कथं तत्त्वं तत्समय व्याहृताचि तत्करणेन अदोषात् स्पष्टं चेदं समस्सुटि इत्यत्र संयडे। अत्र एकः प्रश्नः भवति। तत्र उच्चैरुदात्तः नीचैरुदात्तः समाहारः स्वरितः एतानि सूत्राणि उदात्त अनुदात्त स्वरित बोधकानि सन्ति। तत्र ताल्वादि सभागेषु स्थानेषु उच्चरितः अच उदात्तः भवति। एवमेव ताल्वादि सभागेषु स्थानेषु तत्र नीचैः उच्चरितेषु तत्र उच्चरितः अच अनुदात्तः भवति। एवमेव तत्र उदात्तानुदात्तत्व वर्णधर्मयोः यत्र समाहारः भवति सः अच स्वरितः भवति। अनेन ज्ञायते यत् अच एव उदात्तः भवति, अच एव अनुदात्तः भवति, अच एव स्वरितः भवति। तर्हि यत् प्रतिज्ञानं भवति तत् प्रतिज्ञानं तत्र अचामपि भवति हलामपि भवति। यदा उदात्तादयः स्वराः अज धर्माः सन्ति, अचाम धर्माः सन्ति,
तर्हि हलसु तेषां तथा स्वरितत्वप्रतिज्ञानं कथं भवितुमर्हति इति प्रश्नः। स्वरितत्वस्य अजधर्मत्वात् समः सुट् इत्यादौ अग्रे अनुवर्तमानः हलः कथं तत्त्वम्? अत्र हल वर्तमान हलः यः वर्तते, हल् पदार्थः, तस्य स्वरितत्वप्रतिज्ञानं कथं भवितुमर्हति? उच्यते तत्संव्याहृत संव्राहिताचि तत्करणेन अदोषत्वात्। अर्थात हल संव्राहित अच यद् वर्तते, यदा समाससूत्रं वर्तते, अत्र रु इत्यस्य अनुवर्तनं भवति। अत्र रु इत्यत्र रेफा यः वर्तते सः हल वर्तते। तत्र यद्यपि हलि तत्र स्वरितत्वं नास्ति, रु घटकः यः उकारः तत्र स्वरितत्वं भवितुमर्हति कृत्वा अत्र तथा व्याख्यातुं शक्यते। यथा हल संव्याहित यः अच वर्तते तत्र स्वरितप्रतिज्ञानं कर्तुं शक्यते। एवमेव तत् कथ्यते तत्संव्याहृत अचि तत्करणेन अदोषात्। अत्र प्रमाणं किं वर्तते? स्पष्टं चेदं समासुट् इत्यत्र कय्यटे। समासुट् इति सूत्रस्य व्याख्यानविषये तत्र कय्यटः अयं प्रश्नः तत्र इमं प्रश्नम् उत्थाप्य समाहितवान्। एवं तथा विचारः वर्तते। अत्र अधिकारविषये तत्र विचारः भवति। अधिकार इत्यस्य विषये तत्र ज्ञानं किं रूपेण करणीयम्? अत्र अधिकारः इति कश्चन पारिभाषिकः शब्दः वैयाकरणानाम् आहुषित लोकः प्रसिद्धः यः अधिकारार्थः स एव अत्रापि अधिकारत्वेन गृह्यते इति प्रश्नः भवति। यतोहि लोके प्रसिद्धाः अपि शब्दाः व्याकरणे गृह्यन्ते, एवमेव तत्रैव लोकप्रसिद्धाः अपि शब्दाः तत्र शास्त्रे गृह्यन्ते, एवमेव तत्र शास्त्रप्रसिद्धाः अपि गृह्यन्ते। यथा गुणशब्दः, वृद्धिशब्दः, अत्र पारिभाषिकत्वेन एते शब्दाः गृह्यन्ते। किन्तु केचन एवं भूताः अपि शब्दाः यत्र लोकप्रसिद्धाः अपि तत्ते गृह्यन्ते, एवं रूपेण अपि अस्ति। यदा अत्र कारक इति शब्दः, कारक शब्दः क्रियाजनकत्वं ज्ञानत्वम् आकारकत्वं रूपेण प्रसिद्धः। कारक शब्दः क्रियारूपे अर्थेपि लोके प्रसिद्धः यः वर्तते, सोऽपि तादृशः प्रसिद्धः वर्तते। कारकः नाम क्रियाविधायकः करोति इति कारकः एव रूपेण तत्र तस्य प्रसिद्धिः वर्तते। अत्र कीदृशस्य अधिकारशब्दस्य ग्रहणे तस्मिन् सूत्रे वर्तते। लोकप्रसिद्धस्य अधिकारार्थकस्य अधिकारशब्दस्य आहुषि शास्त्रप्रतिशत् प्रसिद्धस्य अधिकारार्थस्य शब्दस्य ग्रहणं वर्तते इति प्रश्नः भवति। अत्र नागेशभट्टः कथयति, प्रेरणं तद्विषयीभूतं कार्यं वा लौकिकोऽधिकारे वा तत्र शब्दस्य द्विविधं कार्यम्, अर्थबोधः स्वरूपबोधः। अत्र अधिकारशब्दः तत्र अर्थबोधनायपि गृह्यते, स्वरूपबोधनायपि ग्रहीतुं शक्यते। कस्य अत्र ग्रहणं भवति? अर्थबोधकस्य स्वरूपबोधकस्य वा इति प्रश्नः। तत्र एवम् अस्ति, अर्थबोधस्य ग्रहणे तत्र तस्य वचनस्य आवश्यकता नास्ति, केवलं तस्मिन् अर्थे अर्थार्थे तस्य शक्तिर्भवितुमर्हति। तत्र अर्थबोधस्य वचननिरपेक्षत्वात् द्वितीये पर्यवसानेन योगयोगस्थानं फलति। कारणं किमस्ति? यदा अर्थरूपः अधिकारः गृह्यते तत्र शब्दः तत्र अर्थबोधनाय न गच्छति, अपितु यस्मिन् सूत्रे तस्य शब्दस्य अपरस्य सूत्रस्य वा अधिकारः वर्तते तत्सूत्रं तस्मिन् अर्थविशेषे शक्तं भवति। तो शक्त्यैव तादृशस्य अर्थस्य ज्ञानं भवति। एतत् अधिकारसूत्रं
तस्य अर्थस्य विषये तात्पर्यग्राहकं भवति इति रूपेण तत्र अर्थबोधनाय यत्र अधिकारशब्दः अर्थबोधरूपाधिकारः भवति तत्रैव रूपेण ज्ञानं भवति। यत्र स्वरूपबोधनाय गच्छति अर्थशब्दः अधिकारशब्दः तत्र सः शब्दः एव तत्र अर्थबोधनाय गच्छति। एतस्मिन् विषये अग्रेपि कश्चन नूतनः विचारः भविष्यति, तस्मिन् विषये कथयामः। अधुना तत्र यदा तत्र भवति यदा तच्च प्रायः उत्तरयोगेषु क्वचित् पूर्वत्रापि उत्तरयोगेषु अपि गच्छति क्वचित् पूर्वयोगेपि गच्छति। यथा संयोगान्तस्य लोपः इति सूत्रं वर्तते। संयोगान्तस्य इति सूत्रं यद्वर्तते तत्र अष्टमाध्याये पठितमस्ति तत् सूत्रम्। तत्र तस्य स्वरूपमस्ति, कथयामि तावत्। तत्र एवमस्ति, संयोगान्तस्य लोपः, संयोगान्तं यत् पदं तदं तस्य लोपः स्यात् इति तस्य सूत्रस्य अर्थः वर्तते। अत्र एवमस्ति यत् अत्र सर्वस्य लोपस्य प्राप्तौ सत्याम् एणः प्रसिद्धो वाच्यः इस सूत्रेण यणः लोपस्य प्रतिषेधः कथ्यते। भाष्यकारः यणः प्रतिषेधो वाच्यः इति सूत्रस्य प्रत्याख्यान समये तत्र किं कृतवान्, झलोझलि इति सूत्रात् झलः इत्यस्य अनुवर्तनं विदधाति। तेन संयोगान्तं यत् पदं झलन्तं तस्य लोपः स्यात् इत्यर्थः तस्य भवति। तेन झलः एव लोपो भवति, अन्यस्य लोपः न भवति। फलतः झलः लोपस्य कथनात् अत्र यणः लोपस्य प्रतिषेधः स्वतः एव भवति, तत्र प्रवृत्तिरेव न भवति इति कृत्वा अत्र एतस्य स्थितिर्न न जायते। संयोगान्तस्य लोपः इति सूत्रं पूर्वं वर्तते। अष्टमाध्यायस्य द्वितीयपादस्य त्रयोविंशं सूत्रं वर्तते। संयोगान्तस्य लोपः इति सूत्रं, झलोझलि इति सूत्रं षड्विंशं सूत्रं वर्तते। अतः अत्र अनुवृत्तिर्न, अनुवृत्तिः पूर्वसूत्रात् भवति, अनुकर्षणं पश्चात् पठितात् सूत्रात् भवति। झलोझलि इति सूत्रं पश्चात् पठितं वर्तते। अतएव अत्र कथयति नागेशभट्टः, तच्च प्रायः उत्तरयोगेषु, प्रायः इति कथनात् क्वचित् पूर्वयोगेपि पश्चात् योगात् अत्र अनुवृत्तिर्भवति। अनुवृत्तिः पूर्वसूत्रात् भवति, अनुकर्षणं पश्चात् पठितात् सूत्रात् भवति। योग इति शब्दस्यापि अर्थः सूत्रमपि भवति इति कृत्वा पूर्वयोगात् पूर्वसूत्रात्, परयोगात् परसूत्रात् इति अर्थः तस्य निष्पद्यते इति तस्य तात्पर्यम्। तो एवं अधिकार विषये अपि तथा भवति, अनुवृत्ति विषये अपि तथा भवति। स्वरितत्व प्रतिज्ञानात् यादृशं स्वरितत्व प्रतिज्ञानं क्रियते तादृशमेव व्याख्यानम् अत्र जायते। यथा झलोझलि इति सूत्रं यद्यपि अष्टमाध्यायस्य द्वितीयपादस्य षड्विंशं सूत्रं वर्तते, संयोगान्तस्य लोपः इति त्रयोविंशं सूत्रं वर्तते, तथापि तस्मात् सूत्रात् झलोझलि इत्यस्मात् झलः इति पदस्य स्वरितत्व प्रतिज्ञानात् अत्र अनुकर्षणं जायते संयोगान्तस्य लोपः इति सूत्रे भाष्यकारः तथा स्वीकृतवान्। अतएव संयोगान्तं यज्झलन्तं तस्य लोपः स्यात् इत्यर्थः तस्य निष्पद्यते। तेन यणः लोपस्य प्राप्तिरेव नास्ति, प्राप्तौ सत्यां निषेधः, यदा प्राप्तिरेव न स्यात् कथं निषेधः इति कृत्वा यणः प्रसिद्धो वाच्यः इति यद्वार्तिकं
तस्य प्रत्याख्यानं जायते। इत्थं तत्र व्याख्यानं संजातं संयोगान्तस्य लोपः इति सूत्रविषये महाभाष्य। एवं एतस्य स्वरूप विषये विचारः संजातः स्वरितोनाधिकारः इति सूत्रविषये। अधुना तत्र प्रश्नः भवति, किं स्वरितेनाधिकारः इति सूत्रस्य किमपि प्रयोजनं वर्तते न वा? चेद्वर्तते तर्हि किं, चेन्नास्ति तर्हि सूत्रमेव व्यर्थम् इति प्रश्नः भवति। इत्थमेव प्रश्नं मनसि निधाय भाष्यकारः ब्रवीति, किमर्थम् इदम् उच्यते, इदं नाम सूत्रम्। एतस्य समाधानं वदति कात्यायनः, अधिकारः प्रतियोगं तस्या निर्देशार्थः। अधिकारः क्रियते, प्रतियोगं तस्य अनिर्देशार्थः। एतस्य तात्पर्यं किं भवति? अर्थात यत्र यत्र तस्य सूत्रस्य सूत्रघटकस्य पदस्य वा अधिकारः भवति, तस्य तस्मिन् सूत्रे निर्देशः नास्ति। तस्य तत्तत् सूत्रे तस्य पदस्य सूत्रस्य वा अनिर्देशात् तस्य अर्थस्य परिज्ञानाय च प्रतियोगं योगं योगं प्रति, अर्थात प्रत्येकं योगं प्रति तस्य सूत्रस्य अनुवृत्तिर्भवति अधिकारबलात् इति एतस्य तात्पर्यम्। अतएव तत्र प्रश्नः भवति, किमिदं प्रतियोगम् इति। भाष्यकारः तत्र व्याख्याति, योगं योगं प्रति प्रतियोगम्। अत्र वीप्सायाम् अव्ययीभावः, योगं योगम् इति वीप्सा कथ्यते। वीप्सायाम् अत्य यथापदेन प्रतिशब्देन अत्र योगशब्दस्य समासः भवति, अव्ययीभावसमासः। प्रतियोगम् अर्थात् प्रत्येकं योगं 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 प्रति प्रतियोगं प्रति तस्य उपस्थानवर्तः भवति। अर्थात योगे योगे तस्य ग्रहणं मा कार्षम्। किं तात्पर्यम् एतस्य? अर्थात तत्र अधिकारसूत्रे पठितः यः शब्दः तत् अधिकारसूत्रं वा स्वयमेव तस्मिन् सूत्रे गत्वा स्वं स्वम् अर्थं प्रत्याययति। अतः प्रतियोगं प्रत्येकं सूत्रे तस्य पदस्य अथवा तस्य संपूर्ण सूत्रस्य वा तत् तत् योगे पठनस्य आवश्यकता नास्ति इति तात्पर्यम्। अधिकारेणैव तस्य परिज्ञानात्। एवं यदा अंगस्य इति सूत्रस्य अधिकारः वर्तते, तत्र प्रत्येकं सूत्रे अंगस्य इति कथनस्य आवश्यकता न भवति। स्वयमेव तत्र अंगस्य इति पदं सर्वेषु सूत्रेषु संबध्यते अधिकारबलात्। अतः लाभः कः? प्रत्येकं सूत्रे तस्य पठनस्य या आवश्यकता न भवति, उच्चारणस्य आवश्यकता न भवति, अयमेव लाभः। अतएव योगे योगे प्रति तस्य ग्रहणम् अकार्षम् इति तात्पर्यम्। प्रश्नः भवति, अत्र यथा भवान् प्रतिपादयति, किम् अनेनैव सूत्रेण सर्वं भवितुमर्हति वा, किमपि अन्यद्वा करणीयं भवति? किं तात्पर्यम् इत्यस्य? किं गतम् एतत् इयता सूत्रेण, एतत् अर्थात् यत् प्रतिपाद्यते, यत् प्रतियोगम् अस्य उच्चारणस्य आवश्यकता न भवति, किम् एतत् केवलम् अनेन स्वरितेनाधिकारः इति सूत्रेण सर्वं भवितुमर्हति वा न वा इति प्रश्नः। किं गतम् इयता सूत्र एतत् किं गतम् एतत् इयता सूत्रेण, अर्थात किमयम् अर्थः अधिकारशब्देन परिगृहीतः न वा इति प्रश्नः भवति। एतत् सूत्रं भाष्यकारः वदति गतमित्याह, अर्थात् सर्वम् अनेनैव सूत्रेण भवितुमर्हति। कुतः कथं भवितुमर्हति? लोकतः। भाष्यकारस्य इयं शैली भवति, प्रायः लोकेनैव सर्वासां समस्यानां समाधानं विधातुमिच्छति भाष्यकारः।
अत्रापि लोकता इति वदति। तद् यथा लोके अधिकृतः असौ ग्रामे अधिकृतः असौ नगरे इत्युच्यते। यो यत्र व्यापारं गच्छति शब्देन चाप्यधिकृतेन कः अन्यः व्यापारः शक्यः अवगन्तुम् अन्यदतः योगे योगे उपस्थानम्। यदा अत्र कश्चन ग्रामे अधिकृतः भवति, कश्चन नगरे अधिकृतः भवति इति उच्यते। यः अत्र यत्र व्यापारं गच्छति तत्र यः कश्चन व्यापारः भवति तस्मिन् विषये तस्यैव विषयः भवति, अर्थात् स्वयं स्वकीयं तत्र स्पन्दनादिकं कार्यादिकं विदधाति इत्यर्थः। किन्तु शब्दविषये तादृशः नास्ति। शब्दः कथं तत्र व्यापारं कर्तुमर्हति? यतोहि शब्दः तत्र निष्क्रियः भवति, अर्थात् कार्यं कर्तुं न शक्नोति जडत्वात्। तो यः शब्दः परिस्पन्दरूपः शब्दः नास्ति तस्य व्यापारः कथं भवितुमर्हति? यतः कथयति न हि परिस्पन्दरूपः शब्दस्य कश्चन व्यापारः अस्ति इत्यर्थः। तर्हि तथा ज्ञानं कथं भवितुमर्हति? भाष्यकारः प्रतिपादयति शब्देन चापि अधिकृतेन कः अन्यः व्यापारः शक्यः अवगन्तुम् अन्यदतः योगे योगे उपस्थानात्। शब्दस्य तादृशः एव व्यापारः यत् तस्य प्रत्येकं योगे उपस्थानं भवति। प्रत्येकं योगे उपस्थानात् इत्यत्र प्रत्येकं योगे यदा तस्य शब्दस्य उपस्थानं भवति तत्र प्रतिज्ञानात् तदा तेन सूत्रेण तत्शब्द विशिष्टस्य अर्थस्य अवज्ञानं भवति। यदा तत्र सूत्रं वर्तते सुपिच इति सूत्रम्। सुपिच इति सूत्रस्य अर्थः भवति यत् अदन्ताङ्गस्य दीर्घः स्यात् न्यायादौ सुपि। अत्र दन्ताङ्गस्य दीर्घः स्यात् न्यायादौ सुपि इत्यर्थः कथं निष्पद्यते? यतोहि अत्र अतः इत्यस्यापि अनुवृत्तिर्भवति। अतो दीर्घो य इति सूत्रात् एवमेव य इत्यस्यापि तस्मात् सूत्रात् भवति। सुपि इति तु वर्तते एव सूत्रे। अंगस्य इत्यस्य अधिकारः वर्तते। तेन अंगस्य इति षष्ठ्यन्तं पदं तस्य विशेषणं भवति अतः इति। अतः अदन्तस्य अंगस्य अतो दीर्घो इति सूत्रात् तत्र दीर्घ इत्यपि अनुवर्तते। तेन अदन्ताङ्गस्य दीर्घः स्यात् न्ययादौ सुपि। यै इति सुपि इति सप्तम्यन्तस्य विशेषणम्। अतः येन विधिस्तदन्तस्य तत्र एवं नास्ति तत्र अत्र तत्र तदादि विधि भवति। अतएव न्ययादौ सुपि यस्मिन् विधिस्तदावल् ग्रहणे अत्र ग्रहणात् अत्र तदादि विधि भवति। तेन अत्र अदन्ताङ्गस्य दीर्घः भवति न्ययादौ सुपि एव रूपेण अर्थः निष्पद्यते। अत्र अंगस्य इति पदम् आगच्छति यत्र सुपि च इति शब्दाधिकार विषये। यदा अर्थाधिकारः तर्हि अर्थः आगच्छति इति कश्चन विचारः तत्र प्रवर्तते। अधुना अर्थः आगच्छति इति विषयम् आदाय पूर्वं प्रयोजनं दत्तं भवति। अनन्तरं शब्दविषये शब्दविषये तत्र व्याख्यानं भविष्यति भाष्यकारस्य। अत्र अतः इति पदस्य यतोहि तत्र अतो दीर्घो इति सूत्रे अति इति पदे दीर्घ इति पदे य इति पदे तत्र स्वरितत्व प्रतिज्ञानं भवति। फलतः एतेषां त्रयाणामपि पदानाम् अनुवृत्तिर्जायते सुपि च इत्यस्मिन् सूत्रे। एवमेव अंगस्य इति अधिकारसूत्रं वर्तते तस्यापि अत्र अनुवृत्तिर्भवति। फलतः एतस्य सूत्रस्य एवं भूतः अर्थः अदन्ताङ्गस्य दीर्घस्य न्ययादौ सुपि एवं रूपेण एतत् सूत्रस्य अर्थः सम्पद्यते। एवमेव सर्वत्र बोध्यम्।
अदेव अत्र कथयति शब्देन चापि अधिकृतेन कः अन्यः व्यापारः शक्यः अवगन्तुम् अन्यदतः योगे योगे उपस्थानात्। तो शब्दस्य व्यापारः केवलमस्ति योगे योगे उपस्थानम्। तो योगे योगे उपस्थानम् इत्यस्य किं तात्पर्यं वर्तते? अर्थात् प्रत्येकं योगे सः शब्दः स्वकीयम् अर्थं दातुम् उपतिष्ठते। तत्र प्रश्नः भवति यत् भवान् प्रतिपादयति शब्देन चापि अधिकृतेन कः अन्यः व्यापारः शक्यः अवगन्तुम् अन्यतः योगे योगे उपस्थानात्। तत्र योगे उपस्थानेपि तस्य उच्चारणं तु नास्ति। उच्चरितः एव शब्दप्रत्यायको भवति, नानुच्चरितः इति कश्चन नियमः। तर्हि अत्र तस्य शब्दस्य अनुच्चारणात् कथं तादृशस्य अर्थस्य अत्र प्राप्तिर्भवितुमर्हति अधिकारी सत्यपि इति प्रश्नः भवति। तस्यैव तमेव प्रश्नं मनसि निधाय कात्यायनः भवति न वा निर्दिश्यमानाधिकृतात् त्वाद् यथा लोके। अत्र न वा एतत् प्रयोजनमस्ति, अधिकारस्य प्रयोजनं नास्ति। किं कारणं? निर्दिश्यमानाधिकृतत्वात्। निर्दिश्यमानं यदा भवति, निर्दिश्यमानं नाम उच्चार्यमाणम्। उच्चार्यमाणः एव शब्दः प्रत्यायको भवति। प्रतीयमानः शब्दः तत्र अर्थस्य बोधकः न भवति तत्र। तो न वा एतत् प्रयोजनमस्ति। किं कारणं? निर्दिश्यमानाधिकृतत्वात्। निर्दिश्यमानस्य अधिकारः भवति यथा लोके निर्दिश्यमानम् अधिकृतं गम्यते। यदा निर्दिश्यमानं भवति तदा अर्थे तस्य प्रतीतिर्जायते। पदं देवदत्ताय गौः दीयताम्, यज्ञदत्ताय विष्णुमित्राय इत्येवम् उक्तं वर्तते। अत्र देवदत्ताय गौर्दीयताम् इत्यत्र गौः इत्यस्य उच्चारणं वर्तते, दीयताम् इत्यस्यापि उच्चारणं वर्तते। तदा यदा यज्ञदत्ताय विष्णुमित्राय एवं तत्रैव उच्यते गौः दीयताम् इति सर्वस्मात् तस्य सम्बद्धः भवति। यज्ञदत्ता इत्यत्रापि सम्बन्धः भवति, विष्णुमित्राय इत्यत्रापि सम्बन्धः भवति। तेन देवदत्ताय गौः दीयताम्, यज्ञदत्ताय गौः दीयताम्, विष्णुमित्राय गौः दीयताम् एवं रूपेण सर्वत्र उच्चरितात् तादृशः सम्बन्धः जायते। यतो हि तत्र गौरिति गम्यते, गौरित्येति गम्यते, एवमेव तत्र दीयताम् इति क्रियापदमपि गम्यते। तेन गौः दीयताम् इत्यस्य पदद्वयस्य अनुवृत्तिर्भवति यज्ञदत्ता इत्यत्रापि विष्णुमित्रा इत्यादि। अर्थात् तत्र एतत् शब्दद्वयं तत्र प्रत्येकम् अनुवर्तते नाम तस्य तत्र ग्रहणं भवति। अदेव तत्र देवदत्ताय गौः दीयताम्, यज्ञदत्ताय गौः दीयताम्, विष्णुमित्राय गौः दीयताम् एवं रूपेण ज्ञानं भवति। अतएव गौरिति गम्यते। एवम् इहापि अर्थात् सूत्रविषयेपि पदरुज विशिष्पृशो घञ् इति सूत्रं वर्तते। अत्र अनन्तरं सूत्रं वर्तते श्रीस्थिरे। अत्र भावे इत्यस्य अधिकारः वर्तते। तो भावे इत्यस्य अधिकारात् तत्र पदधातो रुजधातो विपूर्वक तत्र विषधातो स्पृशधातो अत्र भावे घञ् भवति। अनन्तरं श्री स्थिरे इत्येव तत्र सूत्रं वर्तते। अतः श्री धातोः स्थिरे अर्थे भावे घञ् भवति। एवं रूपेण एतस्य ज्ञानं भवति अधिकारः। अत्र वचनरहितात् लोकव्यवहारात् एतत् साध्यः अर्थः तथा न गन्तुं शक्यते। यस्मात् हेतोः तत्र यत्र कुत्रापि तस्य उच्चारणम् अस्ति। एवं रूपेण न वा एतत् प्रयोजनमस्ति। किं कारणं? दृश्यमानस्य यत्र कुत्रापि निर्देशः तादृशः भवति, अनिर्देशस्य तादृशं ज्ञानं भवितुं नार्हति इत्यर्थः। यतो हि यत्र यज्ञदत्ता विष्णुमित्रा यत् तस्य ज्ञानं भवति,
अत्र कथं तस्य ज्ञानं क्रियते? यतो हि यज्ञदत्ताय विष्णुमित्रात्र संप्रदान विभक्तिर्वर्तते। तो संप्रदान विभक्त्या सन्निहिता या गौ कर्मिका ददाति क्रिया सा अत्र अपेक्षते। एवमेव अत्र अश्रुतकल्पनायाः श्रुतापेक्षणस्य अत्र तत्र तथा आक्षेपस्य ज्ञानं भवति इति कृत्वा तादृशं ज्ञानं जायते। यत्र कुत्रापि तादृशस्य उच्चारणमेव नास्ति तर्हि तथा ज्ञानं कथं भवितुमर्हति इति प्रश्नः भवति। एतस्मिन् विषये तत्र वार्तिककारः कथयति, अन्यनिर्देशस्तु निवर्तकः तस्मात् परिभाषा। किं तात्पर्यम् एतस्य? अन्यनिर्देशस्तु लोके निवर्तको भवति। यतो हि लोके किं भवति? लोके कदाचित् यथा एतस्य दानम् एतस्मै न भवति इति कृत्वा कश्चन अन्यः शब्दः उच्चार्यते। कथं? यथा देवदत्ताय गौरदीयतां विष्णुमित्राय कम्बलः। तो कम्बल इति शब्दः गो इत्यस्य निवर्तको भवति। तेन देवदत्ताय गौः दीयते, विष्णुमित्राय कम्बलः दीयते। कम्बलः इति गो निवर्तकः भवति। एवं शास्त्रेपि तथा वर्तते। यथा अविधौ भावे इनुण्, तो अत्र इनुण् प्रत्ययः घयः निवर्तकः भवति अविधि विषये। तत्र इनुण् प्रत्ययः भवति, घय प्रत्ययः न भवति। अतः तत्र घय प्रत्ययः एव भवतु, निणुड् प्रत्ययः भवतु, घयः न भवतु। तत्र कथं स्यात्? तत्र उपायं विना कश्चन एवं भूतः उपायः कल्पितव्यः येन सर्वाणि कार्याणि भवन्तु। सः उपायः कः? एतत् परिभाषा रूपः। अतः भाष्यकारः कथयति तस्मात् परिभाषा कर्तव्या एवं रूपेण। अत्र कैयटः एतस्य व्याख्यानं विदधाति घयो निवर्तकः इत्यस्य। यथा एवं इहापि अविधौ भावेनोण् घयः निवर्तकः तस्मात् परिभाषा कर्तव्या इत्यत्र घयः निवर्तकः स्यात् ततश्च आक्रोशे वन्योर्ग्रह इत्यादिषु अनन्तरः इनुण् स्यात्। सति सूत्रे घयः स्वरितत्व प्रतिज्ञानात् अनुवृत्तिर्भवति न तु इनुणः विपर्ययात्। अर्थात् यत्र इनुण् प्रत्ययः कथितः, इनुण् प्रत्ययस्य अनन्तरं तत्र अन्यानि यानि सूत्राणि सन्ति तानि सूत्राणि घय प्रत्ययस्य विधायकानि भवन्ति, तत्र इनुण् प्रत्ययस्य विधायकानि न भवन्ति। यथा अत्र अविधौ इनुण् इति अत्र उक्तं वर्तते। अविधौ इनुण् यत् लिखितं वर्तते कथयामि तावत्। यथा अविधौ भावे इनुण् इति इनुण् प्रत्ययः विधायकं सूत्रं वर्तते। अनन्तरम् आक्रोशे अवन्योर्ग्रहः इति सूत्रमस्ति। अत्र आक्रोशे अवन्योर्ग्रहः इति सूत्रे कस्यापि प्रत्ययस्य कथनं नास्ति। एतस्मात् पूर्वम् अविधौ इनुण् इति सूत्रं वर्तते। अर्थात् आक्रोशे अवन्योर्ग्रहः इति सूत्रे अनुवृत्तिर्भवनीया तत्र कर्तव्यश्चेत् तत्र इनुण् इत्यस्य अनुवृत्तिः करणीया। किन्तु अत्र इनुण् न प्रवर्तते, अभी तो घय प्रवर्तते। यतो हि अत्र घय इत्यस्य अधिकारः वर्तते। पदरुज विशेष पुरुषो घय इत्यस्मात् सूत्रात् अत्र घय इत्यस्य अनुवृत्तिर्भवति स्वरितत्व प्रतिज्ञानात्। अथवा उपस्थितस्यैव अनुवृत्तिश्चेत् करणीया स्यात् तर्हि इनुण् प्रत्ययस्यैव अत्र आक्रोशे वन्योर्ग्रहः इति सूत्रेण इनुण् प्रत्ययस्य विधानं स्यात्। एतस्य तत्र घय प्रत्ययस्य विधानं न भवितुमर्हेत्।
एवमेव प्रतिज्ञानस्य तत्र फलं वर्तते। अतएव उच्यते अविधौ भावेनोडीति घायः निवर्तकः स्यात् तस्मात् परिभाषा कर्तव्या। एतस्यैव तात्पर्यम् अत्र उक्तं वर्तते। घयः निवर्तकः स्यात् ततश्च आक्रोशे वन्योर्ग्रह इत्यादिषु अनन्तरः इनुण् स्यात्। सति सूत्रे घयः स्वरितत्व प्रतिज्ञान अनुवृत्तिर्भवति न तु इनणः विपर्ययः। एवं रूपेण समाधानमत्र दत्तम्। तो एवं एतत् सूत्रस्य प्रयोजनं वर्तते। तात्पर्यं किं भवति? तात्पर्यम् इत्थं यत् चेत् अधिकारः एतत् सूत्रं न क्रियते तर्हि यथा तत्र देवदत्ताय गौर्दीयतां कृष्णमित्राय यज्ञदत्ताय अत्र उपस्थितत्वात् गौः इत्यस्य दीयताम् इत्यस्य अनुवृत्तिर्भवति। तेन देवदत्ताय गौः दीयताम्, यज्ञदत्ताय गौः दीयताम्, विष्णुमित्राय गौः दीयताम् इत्यर्थः निष्पद्यते। किन्तु देवदत्ताय गौः दीयताम् विष्णुमित्राय कम्बला इति कम्बलशब्दात् तस्य निर्वार्थको भवति। यतोहि तत्र कम्बलशब्दः वर्तते। किन्तु यत्र एवम् अस्ति पूर्वसूत्रे तस्य निर्देशः वर्तते, उत्तरसूत्रे निर्देशः नास्ति। यथा अत्र अविधौ भावे इनुण् प्रत्ययस्य अत्र निर्देशः वर्तते, तस्मात् अनन्तरं पठितं यत् सूत्रं वर्तते आक्रोशे वन्योर्ग्रहः, अत्र कस्यचित् प्रत्ययस्य निर्देशः नास्ति। उपस्थितत्वात् इणु प्रत्ययस्यैव अत्र विधानं स्यात्। तेन अत्र तत्र अभिलषितस्य कार्यस्य सिद्धिः न भवितुमर्हति इति कृत्वा एतत् परिभाषासूत्रं क्रियते। तेन यस्य पूर्वस्मात् सूत्रात् अधिकारः वर्तते तत्र सूत्रम् अस्ति यत् पदरुजविशेषस्पृशो घञ् इत्यस्मात् सूत्रादेव अत्र घञ् इति प्रत्ययस्य अत्र विधानं भवति। अन्यस्य इणुणः इति प्रत्ययस्य विधानं भवति परिभाषाबलात् इति सिद्ध्यते। एवमर्थम् इदं सूत्रम्। इत्थम् एतस्य सूत्रस्य प्रयोजनं प्रतिपादितं भगवता भाष्यकारेण अथ च वार्तिककारेण। अत्र एकः प्रश्नः भवति। भवतु नाम भावे इति अधिकारसूत्रं, धातो इत्येव अधिकारसूत्रम्। एतेषाम् अधिकारसूत्राणां तावत् कियत् पर्यन्तम् अधिकारः भवति? अत्र एतत् पर्यन्तमेव अधिकारः भवतु, एतस्मात् सूत्रात् अनन्तरम् एतस्य अधिकारः नास्ति, एतस्य परिज्ञानं कथं भवितुमर्हति इति प्रश्नः। अतएव अत्र अधिकार परिमाण अज्ञानं तु इत्युक्तं वार्तिककृतः। अर्थात अधिकार परिमाण अज्ञानं तु भवति न ज्ञायते कियन्तम् अवधिम् अधिकारः अनुवर्तते, कियन्तम् अवधिम् अधिकारः न अनुवर्तते इत्यस्य परिज्ञानं कथं स्यात्? अत्र भिन्नः कश्चन विचारः उपस्थाप्यते भाष्यकारेण। अधिकार परिमाण ज्ञानार्थं तु इति वदति। अर्थात अधिकार परिज्ञानार्थमपि एतस्य सूत्रस्य अधिकार तत्र सूत्रस्य निर्देशः आवश्यकः वर्तते। अधिकार परिमाण ज्ञानार्थम् एव तर्हि अयं योगः वक्तव्यः। अत्र यद्यपि एव शब्दः दत्तः, एव शब्दः अत्यत्र वस्तुतः अप्यर्थे वर्तते। अधिकार परिमाण ज्ञानार्थमपि एतस्य योगस्य कथनम् आवश्यकं वर्तते। अधिकार परिमाणार्थ ज्ञानार्थ एव तर्हि अयं योगः वक्तव्यः, तर्हि तेन काचन अरुचिः सूच्यते इति वक्तुं शक्यते। अधिकार परिमाणं ज्ञास्यामि, अधिकार परिमाणं ज्ञास्यामि इत्यस्य ज्ञानं कथं भवितुमर्हति? यतोहि सूत्रं वर्तते स्वरितोऽनाधिकारः इति। कथं स्वरितेनाधिकार इत्यनेन अधिकार परिमाणं शक्यं विज्ञातुं? तदा उच्यते अत्र सूत्रस्य छेदः क्रियते। एकं सूत्रस्वरूपं भवति स्वरितेन अधिकारः, अपरं सूत्रस्य स्वरूपं भवति स्वरिते न अधिकारः। यदा स्वरिते न अधिकारः इत्यस्य योगस्य स्वरूपं स्वीक्रियते
तर्हि यावत् स्वरितत्व प्रतिज्ञानं भवेत् तत्र तावत् ततः पूर्वमेव तस्य अधिकारः भवेत्। एवं वक्ष्यामि स्वरिते नाधिकारः इति। स्वरितं दृष्ट्वा अधिकारः न भवति अर्थात् अधिकारः निवृत्तते। यदा सूत्रं वर्तते तत्र विंशतिकात् खः इति सूत्रं वर्तते। विंशतिकात् खः इति सूत्रं विंशति शब्दात् अत्र ख प्रत्ययस्य विधानं भवति इति गम्यते। अत्र अनन्तरं तत्र सूत्रं पठिते। तत्र वर्तते अत्र अपरं सूत्रमस्ति। अनन्तरं तत्र द्वित्रिपूर्वादि पूर्वादण च इति लिखितं वर्तते। द्वित्रिपूर्वादण च इति सूत्रं यद् वर्तते अत्र सूत्रे किं भवति? अत्र स्वरितत्व प्रतिज्ञानं क्रियते। तेन द्वित्रिपूर्वादण च इति सूत्रे खो इति प्रत्ययस्य अनुवर्तनं न भवति इति तात्पर्यं ज्ञायते। तत्र निर्वर्तते। अतएव अत्र प्रतिपादयति कैयटः प्रकृतस्य अधिकार निवृत्ते शब्दान्तरस्य स्वरितत्वं प्रतिज्ञायते। प्रकृतस्य अर्थात यस्य अधिकारः भवति तस्य सूत्रस्य अथवा तत्सूत्र घटकस्य पदस्य अधिकार निवृत्ते शब्दान्तरस्य स्वरितत्वं प्रतिज्ञायते। यत एतस्मात् पूर्वमेव तस्य अधिकारः भवति। यदा विंशतिकात् खो इत्यत्र यः ख प्रत्ययः इत्यत्र स्वरितत्व दर्शनात् द्वित्रिपूर्वाद् इत्यस्य निवृत्तिरनुमीयते। अर्थात तस्मिन् सूत्रे अत्र अण् इति ख इति न अनुवर्तते इति तात्पर्यम्। अत्र विचारः समागतः। यथा पूर्वम् एकः विकल्पः उपस्थापितः आसीत्। अत्र शब्दाधिकारः गृहीतव्यः, अर्थाधिकारो वा गृहीतव्यः, लौकिकः अधिकारो वा गृहीतव्यः, पारिभाषिकः अधिकारशब्दो वा गृहीतव्यः, कीदृशः अत्र अधिकारः गृहीतव्यः इति प्रश्नः भवति। अतएव तम् अर्थमादाय अत्र भाष्यकारः शङ्कते केन इदानीम् अधिकारः भविष्यति। अर्थात् अत्र सूत्रम् अधिकार निवृत्त्यर्थं न तु तद्बोधकम्। अर्थात् सूत्रम् अधिकार निवृत्त्यर्थं भवतु अथवा शब्दस्य अधिकार बोधार्थं वा भवतु। किमर्थम् एतत् सूत्रं स्यात्? यतोहि अत्र सूत्रस्य यदा स्वरितेन अधिकारः इत्युच्यते तदा स्वरितेन स्वरितप्रतिज्ञानात् यत्र शब्दे सूत्रे वा स्वरितत्व प्रतिज्ञानं भवति तस्य उत्तरसूत्रेषु निवृत्तिर्जायते। अथवा स्वरिते न अधिकारः यत्र स्वरितत्व प्रतिज्ञानं भवति तस्मात् पूर्वमेव तस्य अधिकारः भवति। तत्र तस्मात् यत्र स्वरितत्व प्रतिज्ञानं तस्मात् तत्र वा तस्य अधिकारस्य निवृत्तिर्भवति इति वक्तुं शक्यते। कीदृशस्य अधिकारस्य अत्र ग्रहणं भवति? लौकिक उच्यते। लौकिकः अधिकारः नाधिकार इति चेत् उक्तम्। अर्थात् स्वरिते नाधिकारः इत्युक्तं वर्तते। लौकिकः अधिकारः भवान् वदति। एतस्य किं तात्पर्यं? नाधिकारी चेत् उक्तं। किमुक्तम्? अन्य निर्देशस्तु निवर्तकः तस्मात् परिभाषा। अन्य निर्देशकः तन्निवर्तकः भवति यस्मात् हेतोः तत्परिभाषा कर्तव्या। अर्थात् अधिकारार्थमेव तर्हि योगः वक्तव्यः। अर्थात् एतत् सूत्रं यद् वर्तते तत्र अधिकारार्थमेव वर्तते, निवर्तकत्वेन वर्तते। अर्थात् यत्र स्वरिति प्रतिज्ञानं भवति तत् वाक्यम् अर्थात् सूत्रं
अथवा तद्घटकं पदम् उत्तरसूत्रेषु अनुवर्तते। एवं अत्र एतस्य तात्पर्यं जायते। किमुक्तम् अनिर्देशस्तु निवर्तका तस्मात् परिभाषा इति अधिकारार्थमेव तर्हि अयं योगः वक्तव्यः। ननु चोक्तम् अधिकार परिमाणा ज्ञानं तु इति। यदा सूत्रस्य अधिकार विषये चिन्त्यते तदा तत्र कियत्पर्यन्तं कियन्तम् अवधिम् अधिकारः स्यात् इत्यस्य ज्ञानं कथं भवितुमर्हति। अत्र उच्यते यावतिथा अलनुबन्ध्यते तावतः योगानधिकारः अनुवर्तते इति वक्तव्यम्। अर्थात यावतिथा अलनुबन्ध्यते तावतः योगानधिकारः अनुवर्तते। अर्थात यावत् अल अनुबन्ध्यते यावतिथा अलनुबन्ध्यते एतस्य किं तात्पर्यम्? यावतिथा अर्थात यावत् पर्यन्तम् अल अनुबन्धः अलः अर्थात तत्र अल इति अनुबन्धः तत्र वर्तते। अल इत्यनेन अल प्रत्याहार घटकः वर्णः यत्र अनुबन्धत्वेन स्वीकृतः भवति तावतः योगानधिकारः तावतः अर्थात तस्य अनन्तरं तत्र योगस्य अनधिकारः भवति अर्थात तत् अनुवर्तनं न भवति। यदा अत्र द्वित्रिपूर्वान्निष्कात् इत्यत्र इकारः अनुबन्धः कर्तव्यः तेन द्वयोः योगयोः अत्र अनुवृत्तिर्भवति। एवं अन्यत्रापि तस्य ज्ञानं करणीयम्। अत्र प्रत्याहार सूत्रस्थ क्रमेण यथा आकारः अनुबन्धः अनन्तरम् इकारः अनुबन्धः अनन्तरमेव रूपेण तत्र वर्तते। यतोहि इनुण् इत्यत्र इकारानुबन्धः तो इकारानुबन्धः यावत् वर्तते तावत् तस्य अनुवृत्तिर्भवति। अनन्तरं तत्र अण् प्रत्याहारे तत्र अकारानुबन्धः अर्थात् अकारानुबन्धे तस्य निवृत्तिर्भवति। एवम् अत्र विचारः। अतएव अत्र कैयटः तत्र प्रतिपादयति द्वित्रिपूर्वान्निष्कात् इत्यत्र इकारानुबन्धः कर्तव्यः तेन द्वयोः योगयोः अनुवृत्तिर्भवति। अर्थात सूत्रद्वये एव तस्य अनुवृत्तिर्भवति अन्यत्र न भवति इत्यर्थः। अत्र यथा अत्र सूत्रे प्रतिपादितमस्ति यत्र पूर्वम् आगतमासीत् अत्रापि कथ्यते एवं तथैव अत्रापि करणीयं भवति। अत्रापि अत्र अग्रे एतस्मिन् विचारे निष्पन्ने सति पुनः अत्र प्रश्नः भवति अथेदानीं यत्र अल्पीयांशः अलः भूयश्च योगानधिकारः अनुवर्तते कथं तत्र कर्तव्यम्। अत्र अथेदानीं यत्र अल्पीयांशः अलः अर्थात् अनुबन्धः यत्र अल्पः भवति भूयश्च योगानधिकारः योगस्य अनधिकारः अधिकः वर्तते तत्र किं करणीयम्। एतस्य विचारं विदधाति कैयटः कथं पुनर्भिन्नजातीयापेक्षया प्रकर्षप्रत्ययः परमतापेक्षया अल्पे योगा इति चेत् मन्यसे तत्र अल्पीयांशः अलः अथवा बहवः चेत् भूयांशः योगः। यत्र अल्पीयांशः अलः तत्र अल्पयोगः यत्र बहवः अलः तत्र भूयांशः योगः इति तर्हि कस्य निवृत्तिः प्रवृत्तिर्वा स्यात् इति विषये प्रश्नः। एतस्मिन् विषये नागेशभट्टः प्रतिपादयति यावतिथा अल् इति वादी योगे अल्पे योगः बहवो अल् इति मन्यते आक्षेप्ता तु अल्पे हलः बहवः योगः मन्यते। एवं मतभेदानाम् अलाम योगानां च प्रत्येकम् अल्पत्वं बहुत्वं च प्राप्तम्। अर्थात कश्चन मन्यते यत्र वादी अल्पे योगः बहवः अलः मन्यते आक्षेप्ता यः आक्षेपकर्ता भवति अल्पे
अल्पे अल्पे तत्र अलः बहवः योगाः इति मन्यते। अत्रैव मतभेदानाम् अलां योगानां च प्रत्येकम् अल्पत्वं बहुत्वं च प्राप्तं। तस्मात् अलभ्यत्वात् अत्र प्रकर्ष प्रत्यय यत्र प्रकर्षात् तस्य ग्रहणं करणीयम् इति प्रश्नस्य आशयम् अत्र नागेशः प्रकटयति। एतस्मिन् विषये भाष्यकारः समादधाति भूयसि प्राग्वचनम्। भूयसि प्राग्वचनं कर्तव्यम्, प्रागमुत इति वक्तव्यम्। अर्थात अंगस्य प्रागवद वा इति वक्तव्यम्, अर्थात प्रागद्वे इति वक्तव्यम्। माने अर्थात सर्वस्य द्वे प्राक् तत्र अंगस्य इति विकारः भवति। अर्थात अत्र एवं करणीयं यस्मात् सूत्रात् प्राग् यस्य अधिकारः तस्य सूत्रस्य विषये कथनीयम्। यथा अंगस्य इति सूत्रस्य अधिकारः सर्वस्य द्वे इत्यतः प्राग् वर्तते, तर्हि अंगस्य प्राग् द्वे इति सूत्रस्य स्वरूपं कल्पनीयम् इति विषयः। तत्र प्रश्नः भवति भवतु नाम एतत् समाधानं भवतः समीचीनं वर्तते, किन्तु एवं रूपः न्यासः करणीयो वा सूत्रस्य? यस् अंगस्य प्राग् द्वेः इति सूत्रं वा स्यात् इति धिया भाष्यकारः वदति। तत्तर्हि वक्तव्यं। भाष्यकारः कथयति न वक्तव्यं, सन्देहमात्रम् एतद्भवति। तत्र सन्देहः भवति, संदेह मात्रं भवति। तस्मात् प्राग् एतस्य अधिकारः भवति। यतोहि अंगस्य यत्र यत्र अधिकार परिकल्पनेन प्रयोगाणां सिद्धि ज्ञायते तावत् पर्यन्तमेव तस्य अधिकारः। यस्मिन् सूत्रे तस्य अधिकारस्य आवश्यकता नास्ति तस्मिन् सूत्रे तस्य अधिकारः न भवति। अतएव अत्र प्राग् द्वे इति कथनस्य तात्पर्यं वर्तते, किन्तु एतस्य परिज्ञानाय प्राग् द्वेः इति कथनस्य आवश्यकता नास्ति। कथं? तत्र सन्देहमात्रम् एतद् भवति। सर्वसन्देहेषु चेदम् उपतिष्ठते व्याख्यानतो विशेषप्रतिपत्तिर् निसन्देहाद् लक्षणम्। अर्थात् तत्र तादृशः सन्देहः भवति। यत्र यत्र सन्देहः तत्र तत्र व्याख्यानतः निर्णयः करणीयः। व्याख्यानतो विशेषप्रतिपत्तिर् संदेहाद् जागर्ति। फलतः प्रागमुत इति व्याख्याम्। अर्थात एतस्मात् सूत्रात् प्राक् एतस्य अधिकारः इति व्याख्यानेन परिकल्पयामः। यत्र एतस्य सूत्रस्य अधिकारस्य सत्वात् तत्र प्रयोजनं न वर्तते, तत्र एतस्य अधिकारस्य परिकल्पना न क्रियते। यद्येवं नार्थः अनेन योगेन। एवं तत्र तादृशः विचारः वर्तते। तो यत्र एतस्य अधिकारस्य तत्र आवश्यकता नास्ति, तत्र एतत्सूत्रम् अधिकारसूत्रं तत्र न प्रवर्तते। एवं रूपेण अग्रे भूयान् विचारः। यतोहि अधिकविवेचनस्य समयः नास्ति इति कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।